श्रीगुरुभ्यो नमः। हरिः ओम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत नः शृण्वन्नोतिभिः सीदसादनम्। महागणपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीपती धीनामवित्र्यवतु। आनो दिवो बृहतः पर्वतादा सरस्वती यजतागन्तु यज्ञम्। हवन् देवी जुजुषाढा घृताची षड्मान्नो वाचमुषति शृणोतु। वाग्देव्यै नमः। चरणम् पवित्रम् विततम् पुराणम् येन पूतस्तरति दुष्कृतानि तेन पवित्रेण शुद्धेन पूताः अतिपाप्मानमरातिन्तरेम। श्रीसद्गुरुचरणारविन्दाभ्याम् नमः। ॐ भद्रम् कर्णेभिः शृणुयाम देवाः भद्रम् पश्येमाक्षभिर्यजत्राः स्थिरैरङ्गैः स्तुष्टुवागुंसस्तनूभिः व्यशेम देवहितम् यदायुः। स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु। ॐ शान्तिः शान्तिः शान्तिः। ॐ लं नमस्ते गणपतये त्वमेव प्रत्यक्षम् तत्त्वमसि त्वमेव केवलम् कर्तासि त्वमेव केवलम् धर्तासि त्वमेव केवलम् भर्तासि त्वमेव सर्वम् खल्विदम् ब्रह्मासि त्वम् साक्षादात्मासि नित्यम्। ऋतम् वच्मि सत्यम् वच्मि अवत्वम् माम् अवभक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानोचानमवशिष्यम् अवपश्चात्तात् अवपुरस्तात् अवोत्तरात्तात् अवदक्षिणात्तात् अवचोर्ध्वात्तात् अवाधरात्तात् सर्वतो माम् पाहि पाहि समन्तात्। त्वम् वाङ्मयस्त्वम् चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वम् सच्चिदानन्दाद्वितीयोऽसि त्वम् प्रत्यक्षम् ब्रह्मासि त्वम् ज्ञानमयो विज्ञानमयोऽसि। सर्वम् जगदिदम् त्वत्तो जायते सर्वम् जगदिदम् त्वत्तस्तिष्ठति सर्वम् जगदिदम् त्वयि लयमेष्यति सर्वम् जगदिदम् त्वयि प्रत्येति। त्वम् भूमिरापो नलो निलो नभः त्वम् चत्वारि वा आत्मदानि त्वम् गुणत्रयातीतः त्वम् अवस्थात्रयातीतः त्वम् देहत्रयातीतः त्वम् कालत्रयातीतः त्वम् मूलाधारे स्थितोऽसि नित्यम् त्वम् शक्तित्रयात्मकः त्वाम् योगिनो ध्यायन्ति नित्यम्। त्वम् ब्रह्मा त्वम् विष्णुस्त्वम् रुद्रस्त्वमिन्द्रस्त्वमग्निस्त्वम् वायुस्त्वम् सूर्यस्त्वम् चन्द्रमास्त्वम् ब्रह्म भूर्भुवस्वरो। गणादिम् पूर्वमुच्चार्य वर्णादिम् तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तव मनुस्वरूपम्। गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम्। नादः सन्धानम् सगम्भिता सन्धिः सैषा गाणेश विद्या गणकऋषिः विदृद्गायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गङ्गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि
तन्नोदन्ती प्रचोदयात् एकदन्तम् चतुर्हस्तम् पाशमङ्कुशधारिणम् रदम् च वरदम् हस्तैर्बिभ्राणम् मूषकध्वजम् रक्तल्लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूरितम् भक्तानुकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च सृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः नमो व्रातपतये नमो गणपतये नमः प्रमथपतये नमस्ते स्तु लम्बोदरायैकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। ॐ येनेदम् भूतम् भुवनम् भविष्यत्परिगृहीतममृतेन सर्वम् येन यज्ञस्त्रागते सप्तहोता तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माणि प्रचरन्ति धीरा यतो वाचा मनसा चारुयन्ति यत्संवितम् मनः सञ्चरन्ति तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीषिणो यज्ञे गृह्णन्ति विदथेषु धीराः यदपूर्वम् यत्क्षमन्तम् प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानमुत चेतो धृतिश्च यज्ज्योतिरन्तरमृतम् प्रजासु यस्मान्न ऋते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु सुषारथिरश्वानि वयम् मनुष्यान्मे नियुते पशुभिर्वाजिनीवान् हृत्प्रविष्टम् यदचरम् यविष्ठम् तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् रचः सामयजोगम् यस्मिन् प्रतिष्ठा रशनाभाविभाराः यस्मिग्गश्चित्तगम् सर्वमोदम् प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु यदत्र षष्ठम् त्रिशतकम् सुवीर्यम् यज्ञस्य गुह्यम् नवनावमाय्यम् दश पञ्चत्रिगुंशतम् यत्परम् तन्मे मनः शिवसङ्कल्पमस्तु यज्जाग्रतो दूरमुदैतु सर्वम् तच्छुप्तस्य तथैवेति दूरम् गमन् ज्योतिषाम् ज्योतिरेकम् तन्मे मनः शिवसङ्कल्पमस्तु येनेदम् विश्वम् जगतो बभूव ये देवा विमहतो जातवेदाः तदेवाग्निस्तद्वायुस्तच्छूर्यस्तदु चन्द्रमास्तन्मे मनः शिवसङ्कल्पमस्तु ये नद्यौः पृथिवी चान्तरिक्षम् च ये पर्वताः प्रदिशो दिशश्च येनेदम् जगद्व्याप्तम् प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु ये मनोहृदयम् ये च देवा ये दिव्या आपो ये सूर्यरश्मिः ते श्रोत्रे चक्षुषी सञ्चरन्तम् तन्मे मनः शिवसङ्कल्पमस्तु अचिन्त्यम् चाप्रमेयम् च व्यक्ताव्यक्तपरम् च गते सूक्ष्मात् सूक्ष्मतरम् ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु एका च दश च शतम् च सहस्रम् चायुतम् च नियुतम् च प्रयुतम् चार्बुदम् च यद्बुदम् च तन्मे मनः शिवसङ्कल्पमस्तु ये पञ्च पञ्चादश शतकम् सहस्रमयुतम् यद्बुदम् च ये अग्निचित्तेष्टकास्तागम् शरीरम् तन्मे मनः शिवसङ्कल्पमस्तु वेदाहमेतम् पुरुषम् महान्तमादित्यवर्णम् तमसः परस्तात् यस्य योनिम् परिपश्यन्ति धीरास्तन्मे मनः शिवसङ्कल्पमस्तु यस्यैतम् धीराः पुनन्ति कवयो ब्रह्माणमेतम् त्वावृणुतमिन्दुम् स्थावरम् जङ्गमम् द्यौराकाशम् तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरम् ब्रह्म तत्परात् परतो हरिः यत्परात् परतोऽधीशम् तन्मे मनः शिवसङ्कल्पमस्तु परात् परतरम् चैव तत्पराच्चैव यत्परम् यत्परात् परतो ज्ञेयम् तन्मे मनः शिवसङ्कल्पमस्तु
या वेदादिषु गायत्री सर्वव्यापी महेश्वरी ऋग्यजुः सामाथर्वैश्च तन्मे मनः शिवसङ्कल्पमस्तु यो वै देवम् महादेवम् प्रयतः प्रणतः शुचिः यः सर्वे सर्ववेदैश्च तन्मे मनः शिवसङ्कल्पमस्तु प्रयतः प्रणवोङ्कारम् प्रणवम् पुरुषोत्तमम् ओङ्कारम् प्रणवात्मानम् तन्मे मनः शिवसङ्कल्पमस्तु योऽसौ सर्वेषु वेदेषु पठ्यते ह्यगमीश्वरः अकारो निर्गुणो ह्यात्मा तन्मे मनः शिवसङ्कल्पमस्तु गोभिर्जुष्टम् धनेन ह्यायुषा च बलेन च प्रजया पशुभिः पुष्कराक्षम् तन्मे मनः शिवसङ्कल्पमस्तु त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरे रम्ये शङ्करस्य शिवालये देवतास्तत्र मोदन्ति तन्मे मनः शिवसङ्कल्पमस्तु कैलासशिखरावासम् हिमवद्गिरिसंस्थितम् नीलकण्ठम् त्रिनेत्रम् च तन्मे मनः शिवसङ्कल्पमस्तु विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो हस्त उत विश्वतस्पात् सम्बाहुभ्याम् नवति सम्पदत्रैर्द्या वा पृथिवी जनयन् देव एकस्तन्मे मनः शिवसङ्कल्पमस्तु चतुरो वेदानधीयीत सर्वशास्त्रमयम् विदुः इतिहासपुराणानाम् तन्मे मनः शिवसङ्कल्पमस्तु मानो महान्तमुतमानो अर्धकम् मान उक्षन्तमुतमान उक्षितम् मानो वधीः पितरम् मोतमातरम् प्रियामानस्तनुभो रुद्ररीरिषस्तन्मे मनः शिवसङ्कल्पमस्तु मानस्तोकेतनगे मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते तन्मे मनः शिवसङ्कल्पमस्तु ऋतगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेकम् विरूपाक्षम् विश्वरूपाय वै नमो नमस्तन्मे मनः शिवसङ्कल्पमस्तु तद्रुद्राय प्रचेतसे भीढुष्टमाय तव्यसे वोचे वशन्तमगम् हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विसीमतः सुरुचो वेद आवह स बुद्धिया उपमा अस्य विष्ठाः सतश्च यो निवसतश्च विभस्तन्मे मनः शिवसङ्कल्पमस्तु यः प्राणतो निविशतो महित्वैक इद्राजा जगतो बभूव य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य आत्मदा बलदा यस्य विश्व उपासते प्रशिषय्यस्य देवाः यस्य छायावृतम् यस्य मृत्युः कस्मै देवाय हविषा विधेम तन्मे मनः शिवसङ्कल्पमस्तु य रुद्रो अर्द्रम् यो अप्सुय ओषधीषु यो रुद्रो विश्वा भुवना विवेद तस्मै रुद्राय नमो अस्तु तन्मे मनः शिवसङ्कल्पमस्तु गन्धद्वारान् दुराधर्षान् नित्यपुष्टान् करीषिणीम् ईश्वरीगम् सर्वभूतानाम् तामिहोपक्वगे श्रियम् तन्मे मनः शिवसङ्कल्पमस्तु नमकम् चमकम् चैव पुरुषसूक्तम् च यद्विदुः महादेवम् च तत्तुल्यम् तन्मे मनः शिवसङ्कल्पमस्तु य इदगम् शिवसङ्कल्पकम् सदा ध्यायन्ति ब्राह्मणाः ते परम् मोक्षम् गमिष्यन्ति तन्मे मनः शिवसङ्कल्पमस्तु त्वमग्ने रुद्रो असुरो महो दिवः त्वगुम् शब्दो मारुतम् वृक्ष ईशिषे त्वम् वातैररुणैर्यासि शङ्करः त्वम् पूषा विधतः पासि नुत्मना
देवादेवेषु स्वयध्वम् प्रथमाद्वितीयेषु स्वयध्वम् द्वितीयास्तृतीयेषु स्वयध्वम् तृतीयाश्चतुर्थेषु स्वयध्वम् चतुर्थाः पञ्चमेषु स्वयध्वम् पञ्चमाः षष्ठेषु स्वयध्वम् षष्ठाः सप्तमेषु स्वयध्वम् सप्तमा अष्टमेषु स्वयध्वम् अष्टमा नवमेषु स्वयध्वम् नवमा दशमेषु स्वयध्वम् दशमा एकादशेषु स्वयध्वम् एकादशा द्वादशेषु स्वयध्वम् द्वादशास्त्रयोदशेषु स्वयध्वम् त्रयोदशाश्चतुर्दशेषु स्वयध्वम् चतुर्दशाः पञ्चदशेषु स्वयध्वम् पञ्चदशाः षोडशेषु स्वयध्वम् षोडशाः सप्तदशेषु स्वयध्वम् सप्तदशा अष्टादशेषु स्वयध्वम् अष्टादशा एकान्नविपुंसेषु स्वयध्वम् एकान्नविपुंसाविपुंसेषु स्वयध्वम् विपुंसा एकविपुंसेषु स्वयध्वम् एकविपुंसा द्वाविपुंसेषु स्वयध्वम् द्वाविपुंसास्त्रयो विपुंसेषु स्वयध्वम् त्रयोविपुंसाश्चतुर्विपुंसेषु स्वयध्वम् चतुर्विपुंसाः पञ्चविपुंसेषु स्वयध्वम् पञ्चविपुंसाः षड्विपुंसेषु स्वयध्वम् षड्विपुंसाः सप्तविपुंसेषु स्वयध्वम् सप्तविपुंसा अष्टाविपुंसेषु स्वयध्वम् अष्टाविपुंसा एकान्नत्रिपुंसेषु स्वयध्वम् एकान्नत्रिपुंसास्त्रिपुंसेषु स्वयध्वम् त्रिपुंसा एकत्रिपुंसेषु स्वयध्वम् एकत्रिपुंसा द्वात्रिपुंसेषु स्वयध्वम् द्वात्रिपुंसास्त्रयस्त्रिपुंसेषु स्वयध्वम् देवास्त्रिलेकादशास्त्रिस्त्रयस्त्रिपुंसाः उत्तरे भवता उत्तरवर्त्मान उत्तरसत्त्वारः यत्काम इदम् जुहोमि तन्मे समृध्यताम् वयज्ञस्यामपतयो रगीणाम् भूर्भुवः स्वाहा अग्निर्वेवातिश्रितः वाग्हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि वायुर्मे प्राणे श्रितः प्राणो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि सूर्यो मे चक्षुषि श्रितः चक्षुर्हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि चन्द्रमा मे मनसि श्रितः मनो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि दिशो मे श्रोत्रे श्रिताः श्रोत्रगम् हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि आपो मे रेतसि श्रिताः रेतो हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पृथिवी मे शरीरे श्रिता शरीरगम् हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि ओषधिवनस्पतयो मे लोमसु श्रिताः लोमानि हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि इन्द्रो मे बले श्रितः बलगम् हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि पर्जन्यो मे मूर्ध्नि श्रितः मूर्धा हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि ईशानो मे मन्यौ श्रितः मन्युर्हृदये हृदयम् मयि अहममृते अमृतम् ब्रह्मणि आत्मा आत्मनि श्रितः आत्मा हृदये हृदयम् मयि अहममृते
अमृतम् ब्रह्मणि पुनर्म आत्मा पुनराजुरागात् पुनः प्राणः पुनराकूतमागात् वैश्वानरो रश्मिभिर्वावृधानः अन्तस्तिष्ठत्वमृतस्य गोपाः ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतोत इषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुतते नमः यात इषुः शिवतमा शिवम् बभूवते धनुः शिवाशरव्याजातमतजानो रुद्रमृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तयानस्तनुभाषन्तमया गिरिशन्ताभिचाकशीः यामिषुम् गिरिशन्तहस्ते बिभर्षस्तवे शिवाङ्गिरित्रताम् कुरु माहिगंसीः पुरुषम् जगते शिवेन वचसा त्वा गिरिशाक्षावदामसि यथा नः सर्वविज्जगदयक्ष्मजुम् सुमना असते अध्यभोजनधिवक्ता प्रथमो दैव्योऽभिषते अहीगश्च सर्वाञ्जम् भजन् सर्वाश्च यातु मान्यः असौ यस्ताम्रो अरुण उदबभ्रुः सुमङ्गलः ये चेमागुम् रुद्रा अभितो दिक्षुः श्रिताः सहस्रशो वैशागुम् हेड ईमहे असौ यो वसत्पति नीलग्रीवो विलोहितः उदैनम् गोपा अदृशन्नदृशन्नुदहाद्यः उदैनम् विश्वाभूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीदृशे अथो ये अस्य सत्त्वानो हन्तेभ्योऽतरम् नमः प्रमुञ्च धन्वनस्त्वमुभयोराग्नियोज्याम् याश्च ते हस्त इषवः पराता भगवो वप अपतत्यधनुस्त्वगुम् सहस्राक्षशतेषु ते निषेव्यशल्यानाम् मुखा शिवो नः सुमना भव विज्यम् धनुः कवर्दिनो विशल्यो बाणवागुम् पुता अनेशन्नस्येष व आभुरस्य निशम् गतिः याते हेतन्मीनुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानादताय कृष्णवे उभाभ्यामुतते नमो बाहुभ्याम् तव धन्वने परिदे धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यविषुधिस्तमाने अस्मन्निधेहितम् शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः सस्पिञ्जराय श्रीमते पथीनाम् पतये नमो नमो बभ्रुषाय दिव्याधिनेन्नानाम् पतये नमो नमो हरिकेशाय अभीतिने पुष्टानाम् पतये नमो नमो भवस्य हेत्यै जगताम् पतये नमो नमो रुद्राय तताविने क्षेत्राणाम् पतये नमो नमः सूताय हन्त्याय वनानाम् पतये नमो नमो रोहिताय स्थपतये वृक्षाणाम् पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणाम् पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनाम् पतये नमो नमः उच्चैर्घोषाय वृन्दयते पत्नीनाम् पतये नमो नमः कृत्स्नभीताय धावते सत्त्वनाम् पतये नमः
नमः सहमानाय दिव्याधिन आव्याधिनीनाम् पतये नमो नमः ककुभाय निषङ्गिणे सेनानाम् पतये नमो नमो निषङ्गिण इषुधिमते तस्कराणाम् पतये नमो नमो वञ्चते परिवञ्चते स्तारूणाम् पतये नमो नमो निचेरवे परिचरायारण्यानाम् पतये नमो नमः श्रिकाविभ्यो जिगागम् सभ्यो मुष्टताम् पतये नमो नमोऽसि मध्यो नक्तञ्चरभ्यः प्रकृन्तानाम् पतये नमो नम उष्णीषिणे गिरिचराय कुलुञ्चानाम् पतये नमो नम इषुमध्यो धन्वाविभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आगच्छद्भ्यो विसृजद्भ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नम आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्योऽश्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगम्भतीभ्यश्च वो नमो नमो गृच्छेभ्यो गृच्छपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः शुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृभ्यो धन्वकृभ्यश्च वो नमो नमो मृगजुभ्यश्वनिभ्यश्च वो नमो नमः स्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीढुष्टमाय चेषुपते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वरिशीलसे च नमो वृद्धाय च संवृध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे चाचिलाय च नमः शीघ्रियाय च शीभ्याय च नम ऊर्ण्याय चावस्वन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय चापरजाय च नमो मध्यमाय चापजल्भाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रतिसंज्ञाय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय चावसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नम आशुषेणाय चाशुरथाय च नमः शूराय चावभिन्दते च नमो वर्मिणे च वरोधिने च नमो बिल्बिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो धिष्णवे च प्रविशाय च नमो दूताय च प्रहिताय च नमो निषङ्गिणे चेषुधिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च मथ्याय च नमः काट्याय च दीप्याय च नमः सोद्याय च सरस्याय च नमो नाद्याय च वैजम्
हन्ताय च नमः कोऽप्याय च भट्याय च नमो वश्याय च वश्याय च नमो मेघ्याय च विद्युत्याय च नमः ईध्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च रुणाय च नमः शङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थाय च कोल्याय च नमः वार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाद्याय च नमः षष्ट्याय च धेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रपथ्याय च नमः किगंशिलाय च क्षयणाय च नमः कपद्दिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तैप्याय च येत्याय च नमः काट्याय च नमरेष्ठाय च नमो प्रहय्याय च निवेश्याय च नमः पादुंसव्याय च रजस्याय च नमः शुष्याय च हरित्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्म्याय च नमः पर्ण्याय च वर्णशद्याय च नमोपगुरमाणाय चाभिघ्नते च नमः आक्षिधते च प्रक्षिधते च नमो वष्किलिकेभ्यो देवानागुंहृतकेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वक्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रावे अन्धसस्पदे दरिद्रन्नीललोहिता येषाम् पुरुषाणामेषाम् पशूनाम् माभेन्मारोमो येषाम् किञ्चनापमते या ते रुद्रशिवातनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजीतया नो मृडजीवसे इमानुम् रुद्राय तपसे तपद्दिने क्षयद्वीराय प्रभरामहे मतिम् यथा नः शमसद्विपदे चतुष्पदे विश्वम् पुष्टम् ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो वयस्कृति क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुराय चे पिता तदश्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्धकम् मान उक्षन्तमुतमान उक्षितम् मानो बधीः पितरम् मोतमातरम् प्रियामानस्तनुभो रुद्ररीरिषः मानस्तोकेतनये मान आयुषिमानो गोषुमानो अश्वेषुरीरिषः वीरान्मानो रुद्रभामितो वधीर्हविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उत पूरुषघ्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधि च देव ब्रूह्यथा च नः शर्म यच्छद्विबर्हाः सुरिश्रुतम् गर्तसदयुवानम् मृगन्न भीममुपहत्नुमुग्रम् मृडाजलित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निपपन्तु सेनाः परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिता मघबध्यस्तनुष्वमीध्वस्तोकायतनजाय मृडय मीढुष्टमशिवतमशिवो नः सुमना भव परमे वृक्ष आयुधम् निधाय कृत्यम् वसान आचरति नाकम् बिभ्रदागहि विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुम्भेतयोऽन्यमस्मन्निव बन्धुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः
तासामीशानो भगवः पराचीनामुखाकृधी सहस्राणि सहस्रशो ये रुद्रा अधिभूम्या तेषागम् सहस्रयोजने वधन्वानि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधि नीलग्रीवाः शितिकण्ठाः शर्वा अधः क्षमाचराः नीलग्रीवाः शितिकण्ठादिवगम् रुद्रा उपश्रिताः ये वृक्षेषु सस्पिञ्जला नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनाने ये पथाम् पथिरक्षयैलव्युधः ये तीर्थानि प्रचलन्ति श्रीरावन्तो निषङ्गिणः य एतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुम् सहस्रयोजने वधन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यायेऽन्तरिक्षे ये दिवि येषामन्नम् वातो वर्षमिषपस्तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदीचीर्दशोर्ध्वास्तेभ्यो नमस्ते नो मृणयन्तु ते यन्भिष्वो यश्च नो द्वेष्टितम् भोजम् भेदधानी त्र्यम्बकम् यजामहे सुगन्धिम् पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृताते यो रुद्रो अग्नौ यो अप्सुज ओषधीषु यो रुद्रो विश्वा भुवनादिवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषः सुधन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेसौ मनसाय रुद्रन्नमोभिर्देवमसुरन्दुवस्य अयम् मे हस्तो भगवानयम् मे भगवत्तरः अयम् मे विश्वभेषजोऽयम् शिवाभिमर्शनः ये ते सहस्रमयुतम् पाशामृत्योमर्त्यारहन्तवे तान् यज्ञस्य मायया सर्वानवयुजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युम् मे पाहि प्राणानाम् ग्रन्थिरसि रुद्रो माविशान्तकः तेनान्नेनाप्यायस्व सदाशिवो अग्ना विष्णो सजोषसे मा बद्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतम् वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे क्रतुश्च मे स्वदश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुभश्च मे प्राणश्च मे पादश्च मे व्याञ्च महाधीतम् च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रम् च मे दक्षश्च मे बलम् च ओजश्च मे सहश्च आयुश्च मे जना च आत्मा च मे तनूश्च मे जन्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्यैष्ठ्यम् च आधिपत्यम् च मे मन्युश्च मे भावश्च मे वश्च मेऽम्भश्च मे जेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे भस्मा च मे द्राभुजा च मे वृद्धम् च मे वृद्धिश्च मे सत्यम् च मे श्रद्धा च मे जगच्च मे धनम् च मे वशश्च मे कृषिश्च मे क्रीडा च मे बोधश्च मे जातम् च मे जनिष्यमाणम् च मे सूक्तम् च मे सुकृतम् च मे वित्तम् च मे वेद्यम् च मे भूतम् च मे भविष्यच्च मे सुखम् च मे सुपथम् च मरुद्धम् च मरुद्धिश्च मे तृप्तम् च मे तृप्तिश्च मे मतिश्च मे सुमतिश्च मे
शञ्च मे मगश्च मे प्रियञ्च मेनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे गन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सोश्च मे प्रसोश्च मे सीलञ्च मे लगश्च मरुतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयच्च मे जीवातुश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयञ्च मे सुरञ्च मे जगनञ्च मे सोषा च मे सुदिनञ्च मे ऊर्च मे सोनृता च मे पगश्च मे रसश्च मे घृतञ्च मे मधु च मे सन्धिश्च मे सपीतिश्च मे ऋषिश्च मे वृष्टिश्च मे चैत्रञ्च म औद्भिद्यञ्च मे रगिश्च मे रागश्च मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे बहु च मे भोगश्च मे पूर्णञ्च मे पूर्णतरञ्च मे क्षितिश्च मे पूयवाश्च मे नञ्च मे क्षुच्च मे व्रीहयश्च मे यमाश्च मे माशाश्च मे तिलाश्च मे मुक्ताश्च मे खल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गमश्च मे नभश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्वाच मे मृत्तिका च मे गिरगश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे सीसञ्च मे तुरपुश्च मे श्यामञ्च मे लोहञ्च मे द्विश्च म आपश्च मे वीरुधश्च म ओषधयश्च मे कृष्णपक्ष्यञ्च मे कृष्णपक्ष्यञ्च मे ग्राम्याश्च मे पशवहारण्याश्च यज्ञेन कल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एवश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूषा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे शिरौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मेऽन्तरिक्षम् च म इन्द्रश्च मे योश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अगुंशुश्च मे रश्मिश्च मेधाभ्यश्च मेऽधिपतिश्च म उपागुंशुश्च मेऽन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म आश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च म आग्रगणश्च मे वैश्वदेवश्च मे भुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे दिग्राह्याश्च म ऐन्द्राग्रश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हारियोजनश्च मे इध्रश्च मे बर्हिश्च मे वेदिश्च मे धिष्ण्याश्च मे सृचश्च मे चमसाश्च मे ग्रावाणश्च मे स्वरभश्च म उपनवाश्च मे धिषवणे च मे द्रोणकलशश्च मे वायव्यानि च मे भृच्च म आधवनीगश्च म आग्नेयीध्रम् च मे हविर्धानम् च मे ऋहाश्च मे सदश्च मे पुरोडाशाश्च मे पजताश्च मे वभृतश्च मे स्वगाकारश्च मे
अग्निश्च मे घर्मश्च मेऽर्कश्च मे सूर्यश्च मे प्राणश्च मेऽश्वमेधश्च मे पृथिवी च मे दितिश्च मे ऋतिश्च मे द्यौश्च मे चक्वरीरङ्गुलज्योतिषश्च मे यज्ञेन कल्पन्तामृच्च मे सावच मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मगतुश्च मे व्रतम् च मे होरात्रयोर्वृष्ट्या बृहद्रथम् तदे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे त्र्यविश्च मे त्र्यवी च मे नित्यवाच्च मे नित्यौही च मे पञ्चाभिश्च मे पञ्चाभी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्ठवाच्च मे पष्ठौही च मुक्षा च मे वशा च वर्षभश्च मे वेहश्च मे रक्त्वाञ्च मे धेनुश्च म आयुर्यज्ञे कल्पताम् प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् मनो यज्ञेन कल्पताम् वाग्यज्ञेन कल्पतामात्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादश मे तिस्रश्च मे पञ्चदश मे सप्तदश मे नवदश एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतस्रश्च मे ष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे षष्ठाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे बालश्च प्रसवश्चाभिजश्च क्रतुश्च सुभश्च व्यष्णियश्चान्त्यागनश्चान्त्यश्च भौवनश्च भुवनश्चाधिपतिश्च ईडादेवहोर्मनुर्यज्ञनीर्बृहस्पतिरुक्था मदानि विश्वे देवाः सोक्तवाचः पृथिवीमानर्मावाहिगुंसि मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीम् देवेभ्यो वाचमुद्यासकम् शुश्रूषेण्याः मनुष्येभ्यस्तम् वा देवा अवन्तु शोभायै वितरोनुमदन्तु ॐ शान्तिः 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 निधनपतये नमः निधनपतान्तिकाय नमः ऊर्ध्वाय नमः ऊर्ध्वलिङ्गाय नमः हिरण्याय नमः हिरण्यलिङ्गाय नमः सुवर्णाय नमः सुवर्णलिङ्गाय नमः दिव्याय नमः दिव्यलिङ्गाय नमः भवाय नमः भवलिङ्गाय नमः शर्वाय नमः शर्वलिङ्गाय नमः शिवाय नमः शिवलिङ्गाय नमः ज्वलाय नमः ज्वललिङ्गाय नमः आत्माय नमः आत्मलिङ्गाय नमः परमाय नमः परमलिङ्गाय नमः एतत्सोमस्य सूर्यस्य सर्वलिङ्गव्यस्थापयति पाणिमन्त्रम् पवित्रम् सद्यो जातम् प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेदातिभवे भवस्व माम् भवोद्भवाय नमः
वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमथनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानाम् ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो नमो हिरण्यवाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतयेऽम्बिकापतय उमापतये पशुपतये नमो नमः ऋतगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः सर्वो वै रुद्रस्तस्मै रुद्राय नमो अस्तु पुरुषो वै रुद्रः सन्महो नमो नमः विश्वम् भूतम् भुवनम् चित्रम् बहुधा जातम् जायमानम् च यत् सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु कर्धृद्राय प्रचेदसे मेधुष्टमाय तव्यसे वोचे वसन्तमजम् हृदे सर्वो ह्येष रुद्रस्तस्मै रुद्राय नमो अस्तु सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगम् सर्वम् यद्भूतम् यच्च भव्यम् उदामृतत्वस्येशानः यदन्नेनातिदोहति एतावानस्य महिमा अतो ज्यायागश्च पूरुषः पादोऽस्य विश्वाभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोऽध्व उदैः पुरुषः पादोऽस्येहा भवात् पुनः ततो विश्वम् व्यक्रामते शासनानशदे अभि तस्माद्विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्म इत्मः शरद्भविः सप्तास्यासन् परिधरः त्रिः सप्त समिधः कृताः देवायज्ञन्तम् पादाः अपध्वन् पुरुषम् पशुम् तैयज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वभूतः संहृतम् वृषदाज्यम् पशोगस्तागश्चक्रे वायव्याले आरण्यान् ग्राम्याश्च ये तस्माद्यज्ञात् सर्वभूतः ऋचः सामानि जज्ञिरे छन्दागंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभजादतः गावो हजग्निरे तस्मात् तस्माज्जाता अजावयः
यत्पुरुषम् व्यदधुः कतिधा व्यकल्पयन् मुखम् किमस्य तौ बाहू काभूरोपादावुच्येते ब्राह्मणोऽस्य मुखमासीत् बाहूराजन्यः कृतः ऊरोददस्य यद्वैश्यः पद्भ्यागम् शूद्रो अजायत चन्द्रमामनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्यौः समवर्तत पद्भ्याम् भूमिर्दिशः श्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन् यदास्ते घ्राता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवम् विद्वानमृत इह भवति नान्यः पन्था अरणाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाच्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा असन्वशे ह्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिषाण अमुम् मनिषाण सर्वम् मनिषाण सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान् नित्यम् विश्वम् नारायणगम् हरिम् विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगम् शाश्वतगम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्म तत्त्वम् नारायणः परः नारायणपरो ध्याता ध्यानम् नारायणः परः यच्च किञ्चिज्जगत् सर्वम् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगम् हृदयम् चाप्यधोमुखम्
अधोरिष्ट्यापि तस्यान्तेनाभ्यामुपरि तिष्ठति ज्वालमालाकुलम् भाति विश्वस्यायतनम् महत् सन्ततगम् शिलाभिस्तुलम् वत्याकोशसन्निभम् तस्यान्ते सुशिरगम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाच्चिर्विश्वतो मुखः सोऽग्रभुग्विभजन् तिष्ठन्नाहारमजरः कविः तिर्यभूर्ध्वमधः शायी हश्मयस्तस्य सन्तता सन्तापयति स्वम् देहमापादतलमस्तकः तस्य मध्ये वह्निशिखा अणीयो ऊर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थाद्विद्युल्लेखे वभास्वदा नीवारशोकभक्तन्वी पीताभास्वत्यनोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म स शिवः स हरिस्सेन्द्रः सोऽक्षरः परमस्वराट् ऋतकम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् जातवेदसे सुरवामसोमभजाति जतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानावेव सिन्धुम् दुरितात् अग्निः तामग्निवर्णाम् तपसाम् ज्वलन्तीम् वैरोचनीम् कर्मफलेषु जुष्टाम् दुर्गाम् देवीगम् शरणमहम् प्रपद्ये सुतरसि तरसे नमः अग्ने त्वम् पारगानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा पूश्च पृथ्वी बहुलान उर्वी भवातोकायतनयागशय्योः विश्वानि नो दुर्गः जातवेदः सिन्धुन्ननावादुरितातिपर्षि अग्ने अत्रिवन्मनसा गृणानो अस्माकम् बोध्यपिता तनूना पृतनादितगम् सहमानमुग्रमग्निगम् भुवेम पदमात्सहस्थात् स नः परिषदति दुर्गाणि विश्वाक्षामद्देवो अतिदुरितात्यग्निः रत्नोऽधिकमीड्यो अध्वरेषु सनाच्च होतानव्यश्च सत्सि स्वाञ्चाग्ने तनुभम् विप्रजस्वास्मभ्यम् च सौभगमायजस्व गोभिर्जुष्टमयुजो निषिक्तन्तवेन्द्रविष्णोरनुसञ्चरेम नाकस्य पृष्ठमभिसंवसानो वैष्णवीम् लोक इह मादयन्ताम् कात्यायनाय विद्महे कन्याकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् अहम् रुद्रेभिर्वसुभिश्चराम्यहमादित्यैरुत विश्वदेवैः अहम् मित्रावरुणो भाभिभर्म्यहमिन्द्राग्नी अहमश्विनोभा अहम् सोमवाहनसम् बिभर्म्यहम् त्वष्टारभूतभूषणम् भगम् अहम् ददामि द्रविणम् भविष्मते सुप्राप्ये यजमानाय सुन्दते अहम् राष्ट्री सङ्गमनी वसूनाम् चिकितुषी प्रथमा यज्ञियानाम् ताम् मा देवाव्यदधुः पुरुत्रा भूरिस्थात्राम् भूर्या आवेशयन्तीम् मजासो अन्नमत्तियो विपश्यति यः प्राणिति यकीम् शृणोत्युक्तम् अमन्त होमान्त उपक्षयन्ति श्रुधिः श्रुतः श्रद्धिवन्ते वदामि
अहमेव स्वयमिदम् वदामि जुष्टम् देवेभिरुतमानुषेभिः यम् कामयेतन्तमुग्रम् गणोदितम् ब्रह्माणन्तमृषिम् तम् सुमेधाम् अहम् रुद्राय धनुरातनोमि ब्रह्मद्विशेषगमेऽहम् तपामो अहम् जनाय समदम् कृणोम्यहम् द्यावा पृथिवी आविवेश अहम् सुवे पितरमस्य मूर्धन्मम योनिरप्स्वा अन्तः समुद्रे ततो वितिष्ठे भुवनानुविश्वोतामोऽन्द्याम् वष्मणोपस्पृशामि अहमेव वात इव प्रवाम्यारभमाणा भुवनानि विश्वा परो दिवापर एना पृथिव्यै तावती महिना सम्बभूव ॐ शान्त्वा गणपतिम् हवामहे गणपतिमिति गणापतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् उपमश्रवस्तममित्युपमश्रवः तमम् ज्येष्ठराजम् ब्रह्मणाम् ज्येष्ठराजमिति ज्येष्ठ राजम् ब्रह्मणाम् ब्रह्मणः ब्रह्मणस्पते पत आनः न शृण्वन्नोतिभिः ऊतिभिः सीद ऊतिभिरित्योतिभिः सीदसादनम् सादनमिति सादनम् नमो हिरण्यवाहवे नमः सेनान्ये नमः दिशाञ्चपतये नमः नमो वृक्षेभ्यो नमः हरिकेशेभ्यो नमः पशूनाम् पतये नमः नमः सस्पिञ्जराय नमः विषीमते नमः पथीनाम् पतये नमः नमो बभ्रुषाय नमः विव्याधिने नमः अन्नानाम् पतये नमः नमो हरिकेशाय नमः उपभीतिने नमः पुष्टानाम् पतये नमः नमो भवस्य हेत्यै नमः जगताम् पतये नमः नमो रुद्राय नमः आतताविने नमः क्षेत्राणाम् पतये नमः नमः सूताय नमः अहन्त्याय नमः वनानाम् पतये नमः नमो रोहिताय नमः स्थपतये नमः वृक्षाणाम् पतये नमः नमो मन्त्रिणे नमः वाणिजाय नमः कक्षाणाम् पतये नमः नमो भुवन्तये नमः वारिवस्कृताय नमः ओषधीनाम् पतये नमः नम उच्चैर्घोषाय नमः आक्रन्दयते नमः पत्नीनाम् पतये नमः नमः कृत्स्नवीताय नमः धावते नमः सत्त्वनाम् पतये नमः नमः सहमानाय नमः निव्याधिने नमः आव्याधिनीनाम् पतये नमः नमः ककुभाय नमः निषङ्गिणे नमः स्त्रेणानाम् पतये नमः नमो निषङ्गिणे नमः इषुधिमते नमः तस्कराणाम् पतये नमः नमो वञ्चते नमः परिवञ्चते नमः स्थाणूनाम् पतये नमः नमो निचेदवे नमः परिचराय नमः अरण्यानाम् पतये नमः नमः सृगामिभ्यो नमः जिघागुंसभ्यो नमः मुष्णताम् पतये नमः नमो शिवभ्यो नमः
नक्तञ्चरभ्यो नमः प्रकृन्तानाम् पतये नमः नम उष्णीषिणे नमः गिरिचराय नमः पुलुञ्चानाम् पतये नमः नम इषुमभ्यो नमः धन्वाविभ्यश्च नमः वो नमः नम आतन्वानेभ्यो नमः प्रतिदधानेभ्यश्च नमः वो नमः नम आयच्छद्भ्यो नमः विसृजद्भ्यश्च नमः वो नमः नमोऽस्यभ्यो नमः विद्यद्भ्यश्च नमः वो नमः नम आसीनेभ्यो नमः शयानेभ्यश्च नमः वो नमः नमः स्वपद्भ्यो नमः जाग्रद्भ्यश्च नमः वो नमः नमस्तिष्ठद्भ्यो नमः धावद्भ्यश्च नमः वो नमः नमः सभाभ्यो नमः सभापतिभ्यश्च नमः वो नमः नमो अश्वेभ्यो नमः अश्वपतिभ्यश्च नमः वो नमः नम आव्याधिनीभ्यो नमः विविद्धन्तेभ्यश्च नमः वो नमः नम उगणाभ्यो नमः त्रिगुम्भतेभ्यश्च नमः वो नमः नमो गृत्सेभ्यो नमः गृत्सपतिभ्यश्च नमः वो नमः नमो व्रातेभ्यो नमः व्रातपतिभ्यश्च नमः वो नमः नमो गणेभ्यो नमः गणपतिभ्यश्च नमः वो नमः नमो विरूपेभ्यो नमः विश्वरूपेभ्यश्च नमः वो नमः नमो महद्भ्यो नमः क्षुल्लकेभ्यश्च नमः वो नमः नमो रथिभ्यो नमः रथेभ्यश्च नमः वो नमः नमो रथेभ्यो नमः रथपतिभ्यश्च नमः वो नमः नमः सेनाभ्यो नमः सेनानिभ्यश्च नमः वो नमः नमः क्षत्रभ्यो नमः सङ्ग्रहीतृभ्यश्च नमः वो नमः नमस्तक्षभ्यो नमः रथकारेभ्यश्च नमः वो नमः नमः कुलालेभ्यो नमः कर्मारेभ्यश्च नमः वो नमः नमः कुञ्जिष्टेभ्यो नमः निषादेभ्यश्च नमः वो नमः नम इषुकृद्भ्यो नमः धन्वकृद्भ्यश्च नमः वो नमः नमो मृगयुभ्यो नमः शनिभ्यश्च नमः वो नमः नमश्वभ्यो नमः स्वपतिभ्यश्च नमः वो नमः नमो भवाय च नमः रुद्राय च नमः नमः शर्वाय च नमः पशुपतये च नमः नमो नीलग्रीवाय च नमः शितिकण्ठाय च नमः नमः कवर्दिने च नमः युक्तकेशाय च नमः नमः सहस्राक्षाय च नमः शतधन्वने च नमः नमो गिरिशाय च नमः क्षिपिविष्टाय च नमः नमो मेरुष्टमाय च नमः इषुमते च नमः नमो ह्रस्वाय च नमः वामनाय च नमः नमो बृहते च नमः वर्षीजसे च नमः नमो वृद्धाय च नमः संवृध्वने च नमः नमो अग्र्याय च नमः प्रथमाय च नमः नम आशवे च नमः अजिताय च नमः नमः शीघ्रियाय च नमः शीघ्राय च नमः नम ऊर्म्याय च नमः अवस्वन्याय च नमः नमः स्रोतस्याय च नमः द्वीप्याय च नमः
नमो ज्येष्ठाय च नमः कनिष्ठाय च नमः नमः पूर्वजाय च नमः अपरजाय च नमः नमो मध्यमाय च नमः अपगल्भाय च नमः नमो जघन्याय च नमः बुद्धियाय च नमः नमः सोऽभ्याय च नमः प्रतिसज्ञाय च नमः नमो याम्याय च नमः क्षेम्याय च नमः नम उर्वर्याय च नमः खल्याय च नमः नमः श्लोक्याय च नमः अवसान्याय च नमः नमो वन्याय च नमः कक्ष्याय च नमः नमः श्रवाय च नमः प्रतिश्रवाय च नमः नम आशुषेणाय च नमः आशुरथाय च नमः नमः शूराय च नमः अवभिन्दते च नमः नमो वर्मिणे च नमः वरोधिने च नमः नमो बिल्मिने च नमः कवचिने च नमः नमः श्रुताय च नमः श्रुतसेनाय च नमः नमो दुन्दुभ्याय च नमः आहनन्याय च नमः नमो धृष्णवे च नमः प्रमृषाय च नमः नमो दूताय च नमः प्रहिताय च नमः नमो निषङ्गिणे च नमः इषुधिमते च नमः नमस्तीक्ष्णे शवे च नमः आयुधिने च नमः नमः स्वायुधाय च नमः सुधन्वने च नमः नमः श्रुत्याय च नमः पथ्याय च नमः नमः कार्त्याय च नमः नीत्याय च नमः नमः सोद्याय च नमः सरस्याय च नमः नमो नाद्याय च नमः वैशन्ताय च नमः नमः कोप्याय च नमः अभट्याय च नमः नमो वर्ष्याय च नमः अवर्ष्याय च नमः नमो मेघ्याय च नमः विद्युत्याय च नमः नम ईद्ध्याय च नमः आतप्याय च नमः नमो जात्याय च नमः रेष्म्याय च नमः नमो वास्तव्याय च नमः वास्तुपाय च नमः नमः सोमाय च नमः रुद्राय च नमः नमस्ताम्राय च नमः अरुणाय च नमः नमः शङ्गाय च नमः पशुपतये च नमः नम उग्राय च नमः भीमाय च नमः नमो अग्रे वधाय च नमः दूरे वधाय च नमः नमो हन्त्रे च नमः हनीयसे च नमः नमो वृक्षेभ्यो नमः हरिकेशेभ्यो नमः नमस्ताराय नमः नमः शम्भवे च नमः मयोभवे च नमः नमः शङ्कराय च नमः मयस्कराय च नमः नमः शिवाय च नमः शिवतराय च नमः नमस्तीर्थ्याय च नमः कोल्याय च नमः नमः पार्याय च नमः अवार्याय च नमः नमः प्रतरणाय च नमः उत्तरणाय च नमः नम आकार्याय च नमः आलाद्याय च नमः नमः षष्ट्याय च नमः फेन्याय च नमः नमः सिकत्याय च नमः प्रवाह्याय च नमः नम इरिङ्गाय च नमः प्रपथ्याय च नमः नमः किगंशिलाय च नमः शगनाय च नमः नमः कवर्धिने च नमः उलस्तये च नमः नमो गोष्ठ्याय च नमः गृह्याय च नमः नमः कल्प्याय च नमः ज्येष्ठ्याय च नमः नमः काट्याय च नमः
गह्वरेष्ठाय च नमः नमो हृदयाय च नमः निवेश्याय च नमः नमः पागुंसव्याय च नमः रजस्याय च नमः नमः शुष्याय च नमः हरित्याय च नमः नमो लोप्याय च नमः उलप्याय च नमः नम ऊर्व्याय च नमः सूर्याय च नमः नमः पर्ण्याय च नमः पर्णजव्याय च नमः नमोपगुरमाणाय च नमः अभिघ्नते च नमः नम आक्षिदते च नमः प्रक्षिदते च नमः नमो वो नमः किरीटेभ्यो नमः देवानागुम्भृतदेभ्यो नमः नमो विक्षीणकेभ्यो नमः नमो विचिन्वत्केभ्यो नमः नम आनिर्हतेभ्यो नमः नम आमीवत्केभ्यो नमः अणोरणीयान् महतो महीयानात्मा गुहायान् निहितोऽस्य जन्तोः तमः क्रतुम् पश्यति वीतशोको धातुः प्रसादान् महिमानमीशम् सप्त प्राणाः प्रभवन्ति तस्मात् सप्तार्चिषः समिधः सप्त जिह्वाः सप्त इमे लोकारेषु चरन्ति प्राणा गुहाशयान्निहिताः सप्त सप्त अतः समुद्रा गिरगश्च सर्वेऽस्माच्छन्दन्ते सिन्धवः सर्वरूपाः अतश्च विश्वा ओषधयो रसाच्च येनैष भूतस्तिष्ठत्यन्तरात्मा ब्रह्मा देवानाम् पदवीः कवीनामिषिर्विप्राणाम् महिषो मृगाणाम् श्येनो गृध्राणागस्वधितिर्वनानागम् सोमः पवित्रमत्येतिरेभन्ने अजामेकाल्लोहितशुक्लकृष्णाम् बह्वीम् प्रजाम् जनयन्तीगम् सरूपाम् अजोऽप्येको दुषमाणो नुषेदे जहात्येनाम् भुक्तभोगामजोऽन्यः अगुंसः शुचिषद्वसुरन्तरिक्षसद्धोता वेदिशदतिथिर्दुरोडसते नृषद्वरसधृतसभ्यो वसदब्जा गोजा ऋतजा अद्रिजा घृतम् बृहते घृतम् विभिक्षिणे घृतमस्य योनिर्घृते श्रितो घृतमुवस्य धाम अनुष्वधमावहमादयस्व स्वाहा घृतम् वृषभवक्षिहव्यम् समुद्रादूर्मिर्मधुमागुम् उदारदुपागुम् शुनासममृतत्वमानटे घृतस्य नाम गुह्यम् यदस्ति दिक्पा देवानाममृतस्य नाभिः वयन्नाम प्रभ्रवामा घृतेनास्मिन् यज्ञे धारयामानमोभिः उपब्रह्माषिणवक्षस्य वानम् चतुःशृङ्गो मनीद्गौर एतत् चत्वारि शृङ्गात्रयो अस्य पादाद्वे शीर्षे सप्तहस्तासो अस्य त्रिधा बद्धो वृषभो रोदवीति महो देवो मर्त्यागम् आविवेश त्रिधा हितम् पणिभिर्गुह्यमानम् कपिदेवासो घृतमन्वविन्दन् इन्द्र एकगम् सूर्य एकम् जजानवेनादेकग्रस्वधयानिष्टतक्षुः यो देवानाम् प्रथमम् पुरस्ताद्विश्वाधिजो रुद्रो महर्षिः हिरण्यगर्भम् पश्यत जानमानकम् स नो देवः शुभया स्मृत्या संयुनक्तो यस्मात् परन्नापरमस्ति किञ्चिद्यस्मान्नानीरो न ज्यायोऽस्ति कश्चित्
वृक्ष इव स्तब्धो दिवि तिष्ठत्येकस्तेनेदम् पूर्णम् पुरुषेण सर्वम् न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः परेण न कण्डिहितम् गुहायाम् विभ्राजते तद्यतयोऽभिशन्ति वेदान्तविज्ञानसुनिश्चितार्थाः सन्न्यासयोगाद्यतयः शुद्धसत्त्वाः ते ब्रह्मलोके तु परान्तकाले परामृताः परिमुच्यन्ति सर्वे दह्रम् विपापम् परमेष्मभूतम् यत्पुण्डरीकम् पुरमध्यसर्गस्थम् तत्रापि दक्रम् गगनौ विशोकस्तस्मिन् यदन्तस्तदुपासितव्यम् यो वेदादौ स्वरः प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परः स महेश्वरः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचकम् शमयतु अन्तरिक्षकम् शान्तम् तद्वायुना शान्तम् तन्मे शान्तकम् शुचकम् शमयतु द्यौः शान्ता सादित्येन शान्ता सा मे शान्ता शुचकम् शमयतु पृथिवी शान्तिरन्तरिक्षकम् शान्तिर्द्यौः शान्तिर्दिशः शान्तिरवान्तरदिशाः शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिश्चन्द्रमाः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरोषधयः शान्तिर्वनस्पतयः शान्तिर्गौः शान्तिरजा शान्तिरश्वः शान्तिः पुरुषः शान्तिर्ब्रह्म शान्तिर्ब्राह्मणः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे अस्तु शान्तिः तदाहकम् शान्त्या सर्वशान्त्या मह्यम् द्विपदे चतुष्पदे च शान्तिम् करोमि शान्तिर्मे अस्तु शान्तिः ये श्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यम् धर्मश्चैतानि वोत्तिष्ठन्तमनोत्तिष्ठन्तु मामागश्रीश्च ह्रीश्च धृतिश्च तपो मेधा प्रतिष्ठा श्रद्धा सत्यम् धर्मश्चैतानि मामाहासिषुः उदायुषा स्वायुषो दोषधीनागम् व्रसेनोत्पर्जन्यस्य शुष्मेणोदस्थामवृतागम् अनु तच्चक्षुर्देवहितम् पुरस्ताच्छुक्रमुच्चरत् पश्येम शरदः शतम् जीवेम शरदः शतम् नन्दाम शरदः शतम् मोदाम शरदः शतम् भवाम शरदः शतकम् शृणवाम शरदः शतम् प्रब्रवाम शरदः शतमजीदास्याम शरदः शतम् योक्ष सूर्यम् दृशे य उदगान्महतोर्णवाद्विभ्राजमानः शरीरस्य मध्यात् समावृषभो लोहिताक्षः सूर्योऽधिपश्चिन्मनसा पुनातु ब्रह्मणश्चोतन्यसि ब्रह्मण आणीस्थो ब्रह्मण आवपनमसि धारितेयम् पृथिवी ब्रह्मणा मही धारितमेनेन महदन्तरिक्षम् दिवन्दाधार पृथिवीगम् सदेवा यदहम् वेद तदहम् धारयाणि मामद्वेदो दिविस्रसत् मेधामनीषे माविशतागम् समीचीभूतस्य भव्यस्यावरुध्यै सर्वमायुरयाणि सर्वमायुरयाणि आभिर्गीर्भिर्यदतो न ऊनमाप्यायय हरिवो वर्धमानः यदा स्तोतृभ्यो महि गोत्रारुजासि भूयिष्ठभाजो अधते स्याम ब्रह्म प्रावादि
विश्वतन्नो मासीत् पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ तत्सत् श्रीरामकृष्णार्पणमस्तु।